विषयः द्वैतवेदान्ते उपनिषत्प्रस्थानं प्रस्तोतारः डॉक्टर ए.वी. नागसंपिगे महाभागाः बेङ्गलूरु। अत्र प्रतिपाद्यविषयाः क्रमेण ईशावास्योपनिषत् प्रथमं, तदनु केनोपनिषत्, अनन्तरं कठोपनिषत्, अनन्तरं प्रश्नोपनिषत्, अनन्तरं मुण्डकोपनिषत्, ततः माण्डूक्योपनिषत्, तैत्तिरीयोपनिषत्, ऐतरेयोपनिषत्, छान्दोग्योपनिषत् तथा बृहदारण्यकोपनिषत्। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। अभ्रमं भङ्गरहितम् अजडं विमलं सदा आनन्दतीर्थमतुलं भजे तापत्रयापहम्। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। श्री गुरुभ्यो नमः। हरिः ओम। तमेवं विदित्वा अतिमृत्युमेति नान्यः पन्थाः अयनाय विद्यते इति भगवती श्रुतिः तत्त्वज्ञानमेव मोक्षसाधनं ब्रवीति। तादृशं च तत्त्वज्ञानं तदैव हि उत्पद्यते यदा उपनिषदां ब्रह्मसूत्राणां वेदानाञ्च अध्ययनं क्रियासमपि व्याहारेण भवति। तत्र त्रीणि प्रस्थानानि हि प्रसिद्धानि जगति। गीताप्रस्थानम्, उपनिषत्प्रस्थानं, सूत्रप्रस्थानं चेति। एतेषां त्रयाणामपि अध्ययनेन सर्वे निर्मलतत्त्वज्ञानिनो भवन्तीति तु निश्चप्रचम्। तदर्थमिदानीम् आनन्दतीर्थभगवत्पादाचार्यप्रणीत भाष्यानुरोधेन दशोपनिषदां संक्षिप्ता एका विवृतिः इतः परं प्रदीयते। तत्र आदौ दशोपनिषदः प्रसिद्धाः विद्यन्ते। ईशकेन कठप्रश्नमुण्डमाण्डूक्यतित्तिरिः ऐतरेयञ्च छान्दोग्यं बृहदारण्यकं तथा इति दशोपनिषदः प्रसिद्धाः विद्यन्ते। तत्र शुक्लयजुर्वेदीय काण्वशाखागत वाजसनेयसंहितागतेयम् उपनिषत् याज्ञीयमन्त्रोपनिषदित्यपि पठ्यते। इयञ्च उपनिषत् भगवता नारायणेन द्रष्टा अथ च चतुर्मुखब्रह्मणा। अनन्तरञ्च अस्य ऋषिः भवति स्वायम्भुवमनुः। उक्तञ्च भगवत्पादाचार्यैः स्वायम्भुवस्वदौहित्रं विष्णुं यज्ञाभिधं मनुः ईशावास्यादिभिर्मन्त्रैः तुष्टावावहितात्मना। कथात्र श्रीमद्भागवते श्रूयते। अष्टमस्कन्धे भगवान् नारायणः यज्ञनाम्ना अवततार। तस्य अनुग्रहः महानेव आसीत् स्वायम्भुवमनौ। स हि अलकनन्दायाम् अखण्डं तपश्चचार। तस्मिन्नवसरे हि दैत्याः तं जग्धुं समागतवन्तः। भगवती दत्तमनाः असंप्रज्ञातसमाधौ स्थितः स्वायम्भुवमनुः एतान् ईशोपनिषन्मन्त्रान् ददर्श इति भागवते स्फुटं प्रतीयते। उक्तञ्च भगवता बादरायणेन आत्मावास्यमिदं सर्वं यज्जगत्यां जगन्मन इति। एवञ्च अस्य द्रष्टा भवति स्वायम्भुवमनुः। अत्र प्रतिपाद्यो देवता भगवान् नारायणः। छन्दस्तु अक्षरपरिगणनया विज्ञेयः। अस्याम् उपनिषदि नैके विषयाः प्रतिपादिताः सन्ति। तत्र प्रथमं ब्रह्मज्ञानमाप्तुकामस्य अधिकारिणः तृष्णाविच्छेदः अत्यन्तम् आवश्यकः। अत एव प्रथममन्त्रे इदमभिधीयते ईशावास्यमिदं सर्वं
यत्किंच जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः माग्रथ कस्य स्विद्धनम्। माध्वभाष्यरीत्या अस्य तु अयमर्थः। सर्वमपि इदं विश्वं प्रवृत्त्यर्थं प्रकृत्याश्रितम्। अत्र प्रकृतिर्नाम जडप्रकृतिः, तदभिमानिनी लक्ष्मीश्च भवति। एवञ्च सृष्टिस्थितिप्रलयसर्गमहाविभूतिवृत्तिप्रकाशनेमावृतिबन्धमोक्षाः यस्या अपाङ्गलवमात्रत ऊर्जिता सा श्रीः यत्कटाक्षबलवती अजितन्नमामि इति 12 स्तोत्रे भगवत्पादाचार्योक्तदिशा सर्वस्य जगतः श्रीः कारणतया प्रतिपादिता विद्यते। सापि भगवतः नारायणस्य अधीना विद्यते। एवञ्च समग्रमपि इदं विश्वं चराचरात्मकं भगवतो नारायणस्य अधीनमस्ति। अतः जीवानाम् अनादिकर्मानुसारेण तत्तद्योग्यतानुसारेण च यद् भगवान् ददाति तदेव हि जीवस्य अवशिष्यते। जीवः बहु आप्तुम् अभिलषति, परन्तु तन्न लभ्यते। तस्मात् मागृधः कस्य स्विद्धनं, कस्यचिदपि प्रभोः सकाशे गत्वा धनं नैव याचयतु भवान् इति तृष्णाविच्छेदं प्रथममन्त्रे बोधितम्। सर्वेषामपि ज्ञानिनाम् इदमत्यन्तम् आवश्यकम्। तृष्णाविच्छेदसमनन्तरं विहितं वर्णाश्रमोचितं कर्म सर्वैरपि अवश्यम् अनुष्ठेयम् इत्याह भगवती उपनिषत्। तत्र कुर्वन्नेवेह कर्माणि जिजीविषेत् शतगुं समाः एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे। कर्म पापं न लिप्यत इति न लिप्यत एव। कस्य पापलेपो भवति इत्युक्तौ यः परोक्षज्ञानावस्थायां वा अपरोक्षज्ञानावस्थायां वा श्रुतिस्मृत्युक्तं कर्म जहाति परित्यजति तस्य तु पापलेपो भवत्येव। अत्र च नूतना काचन विचारप्रणाली मध्वभगवत्पादाचार्यैः प्रतिपादिता विद्यते। अज्ञस्य कर्मलिप्येत कृष्णोपास्तिमकुर्वतः ज्ञानिनोऽपि यतोः करासः आनन्दस्य भवेत् ध्रुवम् इति अस्य अयमाशयः। अज्ञानिना कर्म अवश्यं कर्तव्यमेव। अंतःकरणशुद्धिद्वारा ज्ञानसम्पादनहेतुत्वात् अज्ञानिना कर्म अवश्यं कर्तव्यम्। तदनन्तरं बिम्बसाक्षात्कारो भवति, अपरोक्षज्ञानम् उत्पद्यते। अपरोक्षज्ञानानन्तरं स जीवन्मुक्त इति कथ्यते। तस्याम् अवस्थायां तु कर्मणः किमपि कृत्यं न प्रतीयते इति अपरोक्षज्ञानानन्तरं जीवन्मुक्तस्य वेदोक्तकर्मानुष्ठानेन न किमपि प्रयोजनं प्रतीमः इति केचन व्याचक्षते। परन्तु मध्वाचार्याः आहुः यदि ह्यहम् अवर्तेयं जातु कर्म अतन्द्रितः इति भगवद्गीतोक्तदिशा यदि ज्ञानिभिः श्रुतिस्मृत्युक्तं कर्म नानुष्ठीयते तर्हि अज्ञानिनोऽपि तथैव वर्तन्ते। एवञ्च लोकसङ्ग्रहार्थं तैः अवश्यं विहितं कर्म अनुष्ठेयम्। अथ च अपरोक्षज्ञानानन्तरं यदि स्वोचितं कर्म परित्यज्यते तर्हि मुक्तौ स्वीययोग्यतानुगुण आनन्दावाप्तिः न भवति। मुक्तिर्नाम यावद्योग्यानन्दाभिव्यक्तिः मुक्तिः। द्वैतसिद्धान्तरीत्या मुक्तिर्हित्वा अन्यथारूपं स्वरूपेण व्यवस्थितिः। स्वरूपेण व्यवस्थितिर्नाम सर्वेषामपि जीवानां योग्यतानुगुण्येन आनन्दस्य निस्सीमा अखण्डा च या अभिव्यक्तिर्भवति सा मुक्तिरिति शास्त्रेषु गीयते। एतादृश्यां मुक्तौ यः सोचितं कर्म अपरोक्षज्ञानानन्तरं त्यजति तस्य तु स्वयोग्यानन्दाभिवृद्धिः न भवति इति प्रत्यवायोऽपि श्रुतः। तस्मात् अपरोक्षज्ञानिनामपि अवश्यं श्रुतिस्मृत्युक्तं कर्म करणीयम् इति विज्ञेयम्। अनन्तरं सपर्यगादिति मन्त्रेण ब्रह्म निर्विकारं
प्राकृतगुणरहितम् अप्राकृतज्ञानानन्दादिगुणम् इत्यादि ब्रह्मस्वरूपम् उपवर्णितम्। विद्यांच अविद्यांच इत्यादि मन्त्रद्वयेन तत्त्वज्ञानं सम्पादनीयम्। अथ च अज्ञानं विपरीतज्ञानं यदस्ति लोके तदपि खण्डनीयमित्यपि अस्य अभिप्रायविशेषः उपवर्णितः आचार्यपादैः। अग्नेन सुपथाराय इत्यादि मन्त्रेण भगवति प्रार्थना विहिता। एवम् अस्याः उपनिषदः सारः। तदनन्तरं द्वितीया केनोपनिषत् भवति। सामवेदीय जैमिनि शाखागत तलवकार ब्राह्मणगतेयम् उपनिषत्। यद्यपि इयम् उपनिषत् प्रश्न रूपा प्रतीयते। कोत्र प्रष्टा को वा प्रतिवक्तेति न प्रतीमः। अत्र तु पौराणिकवाङ्मयम् उपजीव्य मध्वभगवत्पादाचार्यैः अत्र भगवान् चतुर्मुखः अथ शङ्करः उभावपि द्रष्टारो इति व्याख्या व्यधायि। वैजयन्ते समासीनम् एकान्ते चतुराननं विष्णोः विविदुषुस्तत्त्वं पर्यपृच्छत् सदाशिवः इति पौराणिकी विस्तृतिः विवृतिः भगवत्पादाचार्यैः प्रदत्ता विद्यते। एवञ्च भगवता शङ्करेण पृष्टं केनेषितं पतति प्रेषितं मनः केन प्राणः प्रथमः प्रैतियुक्तः केनेषितां वाचमिमां वदन्ति चक्षुश्रोत्रं कवुदेवो युनक्ति। अस्य प्रश्नस्य अयमाशयः सर्वेषाम् इन्द्रियाणां सर्वस्यापि जगतः कः नियन्ता केन प्रेरितमिदं सर्वमपि जगत् तदीयं कर्म करोति इति प्रश्नः। अस्य तु प्रत्युत्तरं दत्तं श्रोत्रस्य श्रोत्रं मनसो मनः वाचोह वाचं सर्वेष्वपि इन्द्रियेषु नाडीषु तथा जीवे अंतर्यामितया भगवानास्ते तदनुग्रहेणैव हि सर्वमिदं जगत् प्रवर्तते। यद्यपि अभिमानिव्यपदेशस्तु विशेषानुगतिभ्यामिति सूत्रानुसारेण जडानामिन्द्रियाणां न प्रवर्तकत्वं चक्षुः इत्यस्य चक्षुरभिमानी सूर्यः इत्यर्थः। मनश्शब्देन च मनोभिमानी भगवान् शङ्करो गृह्यते। एवं हि प्रक्रिया भवति। एवञ्च सर्वेषामपि इन्द्रियाणाम् इन्द्रियनियन्तॄणां देवानामपि भगवान् विष्णुरेव प्रवर्तको भवति। तेनैव हि सर्वमपि इदं विश्वं प्रवर्तते इति तु सारः। अत्र चतुर्मुखब्रह्मणा इदमपि अभिहितमस्ति। ब्रह्म नारायणाख्यं परं ब्रह्म अनन्तकल्याणगुणपरिपूर्णं निर्दोषञ्च भवति। तादृशञ्च ब्रह्मस्वरूपम् अवश्यम् अस्माभिः अस्मदीययोग्यतानुसारेण विज्ञेयम्। परन्तु न कस्यापि भगवान् पूर्णतया प्रतीयते। यथा कलशमपि पूर्णमस्ति, सरः अपि पूर्णमस्ति, नदी अपि पूर्णा भवति, सागरमपि पूर्णं भवति। तद्वत् भगवज्ञानमपि तत्तद्योग्यानुसारेण जीवानां पूर्णं भवति। परन्तु न कोऽपि जीवः परमात्मानं पूर्णतया वेत्ति। नापि रमापि या वेदान्ते समना इति कथिता, समना इति नामैव तस्या स्वरूपं निर्दिशति। समा प्लस् न देशकालाभ्यां हरेः समाना भवति, गुणैस्त्वसमा भवति। एवञ्च स तु निरवधिकानन्तानवद्यकल्याणगुणपरिपूर्णः। रमा तु स्वातन्त्र्यरहिता, स्वतन्त्रस्तु एकल एव भगवान् विष्णुः। एवञ्च सर्वे जीवाः परतन्त्रा भवन्ति। एवं सर्वमपि इदं जगत् रमाब्रह्मादिकं न परमात्मानं पूर्णतया वेत्ति।
अस्माभिः भगवान् विज्ञात इति प्रतीयते। अविज्ञातं विजानतां विज्ञातम् अविजानतां भगवान् विज्ञात इव प्रतीयते। अविज्ञातस्य अंशस्य बहुत्वात् सः अविज्ञात इत्यपि ज्ञानिभिः कथ्यते। अस्याम् उपनिषदि एतदपि प्रतिपादितमस्ति, इह चेदवेदीदथ सत्यमस्ति न चेदिहावेदीत् महती विनष्टिः। अस्मिन् जन्मनि यदा विप्रत्वमासादितं ब्राह्मण्यमासादितं तत्त्वज्ञानयोग्यता भगवता प्रदत्ता, तस्मिन् अवसरे यदि अस्माभिः ज्ञानं न सम्यक् सम्पाद्यते तर्हि महती विनष्टिर्भवतीति अवश्यं सर्वैरपि तत्त्वज्ञानयोग्यैः तत्त्वज्ञानं सम्पादनीयं। त्रैवर्णिकानां तु वेदे उपनिषदि अधिकारः अस्ति, अन्येषां तु स्त्रीशूद्रब्रह्मबन्धूनां तन्त्रज्ञानेऽधिकारिता इत्युक्तदिशा पुराणादीनाम् अध्ययनेन तत्त्वज्ञानसम्पादनं भगवतः उपासनं च सर्वैरपि कर्तुं शक्यते इति सर्वेषां तत्तद्योग्यतानुसारेण भवति मुक्तिः इति तु निष्कण्टकः पन्थाः। इयञ्च ब्रह्मविद्या गुरुणा उपदिष्टापि तस्मिन्नेव प्रतितिष्ठति। यः तपः दमः कर्म च नितान्तमनुतिष्ठति। तपो नाम कृच्छ्रचान्द्रायणादिकं, दमः नाम इन्द्रियनिग्रहः, कर्म इत्यस्य विहितं स्वाश्रम स्ववर्णाश्रमोचितं कर्म इत्यर्थः। अथ च वेदाः सर्वाङ्गानि सत्यमायतनं। विद्यायाः अभिवृद्धिरपि अस्माभिः अपेक्षिता विद्यते। सा च तदा अभिवर्धते यदा वेदाः अधीयन्ते, अथ च वेदाङ्गानि अधीयन्ते, शिक्षा व्याकरणादयः। अथ च सत्यं, सत्यपदार्थस्य तु मध्वाचार्यैः एवमर्थः उपवर्णितः ब्रह्ममीमांसाशास्त्रम्। ब्रह्ममीमांसाशास्त्रमिह सत्यशब्देन कथ्यते इति। तत्र प्रमाणानि तु आकरग्रन्थ एव व्यक्तानि भवन्ति। एवञ्च ब्रह्ममीमांसाशास्त्रेण भगवतः निर्मलं ज्ञानं सम्पादयितुं शक्यते इति तु अस्याः उपनिषदः सारः भवति। तदनन्तरं कठोपनिषत् भवति। कृष्णयजुर्वेदीय कठब्राह्मणगा इयमुपनिषत् उषन्हवै वाजस्रवसः सर्ववेतसन्ददौ इति उद्दालकः यदा सर्वस्वं द्विजानां दास्यति तदा तत्र दुर्बलाः गावः अपि आसन्, ता अपि प्रदत्ताः विप्राणां। यैः कोऽपि उपकारः स्वीकर्तॄणां प्रतिगृहीतॄणां भवति, तदर्थं प्रतिषेधो व्यधायि नचिकेतसा। तदानीं पित्रा शापः प्रदत्तः, गच्छतु भवान् यमसदनमिति। तत्र दिनत्रयं यावत् भगवान् यमः कार्यान्तरं व्यापृतः, तत्र नासीत्। तदनन्तरम् आगतः, ब्रह्मचारिणं च स्तवति, तं ब्रवीति, तिस्रो रात्रिर्यदवात्सीत् गृहे मे, नमस्ते ब्रह्मन् अतिथिर्नमस्यः, यतो हि भवान् अतिथित्वेन इह समागतः। भवतः नमस्काराणि समर्पये, आतिथ्यमत्र विधास्यामि। दिनत्रयपर्यन्तं यतः भवान् निराहारी अत्र विराजमानः, अतएव भवतस्तोषार्थं 3 वराणि प्रदास्ये। प्रथमं वरं याचतु भवान् इत्याह यमः। तदा तु नचिकेतः अब्रवीत्, शान्तसङ्कल्पः सुमना यथा स्यात्, वीतमन्युर्गौतमो माभिमृत्यो, त्वत्प्रसृष्टं माभिवदेत् प्रदीतः, त्वया विसर्जितः अनुगृहीतः। यदा अहं पुनरपि भुवं पितुः पादस्य आश्रमं गच्छामि तदा प्रथमं यथा मयि अविच्छिन्ना प्रीतिरासीत् तादृशी प्रीतिः पुनरपि पितुः मयि प्रवर्ततु।
सः सर्वदापि मयि अनुग्रहपरो भवतु इति प्रथमो वरः याचितः, प्रदत्तोपि भगवता यमेन। द्वितीयस्तु वरः याचितः, प्रते ब्रवीमि तदमेन बोध, यस्याम् इष्टौ षष्ट्युत्तरत्रिशत इष्टिकाः यस्मिन् यज्ञे विधीयन्ते तत्र इष्टिकागतभगवद्रूपाणि यानि भवन्ति अग्नौ च विचिन्तनीया भगवन्मूर्तिः का भवति, कथञ्च अग्नौ उपासना कर्तव्या इत्येतद् रहस्यं भवता प्रदेयमिति प्रार्थितः भगवान् यमः सर्वमपि इदं रहस्यम् उपदिदेश। यत् यमेन उपदिष्टं तत्सर्वम् अन्ववदत् नचिकेताः। तेन सन्तुष्टः यमः, तवैव नाम्ना भविता अयमग्निः इति पुनरपि अन्यं वरं प्राचीकषत्। तदनन्तरं तृतीयो वरः पृष्टः, येयं प्रेते विचिकित्सा मनुष्ये अस्तीत्येके नायमस्तीति चेके एतद्विद्याम् अनुशिष्टस्त्वयाहम् एतत् तृतीयेन वृणे वरेण। मध्वाचार्याणां व्याख्यानुसारेण अस्य अर्थः कश्चन नूत्नो विद्यते। शङ्कराचार्याणां व्याख्यानुगुण्येन तु यः जीवः एतं शरीरं तत्याज तदनन्तरं यमपत्तनं गच्छति, यत्र क्वापि गच्छति, देहातिरिक्तः कश्चन जीवः विद्यते न वा इति विप्रतिपत्तिः प्रादर्शी इति शङ्कराचार्याणां व्याख्या प्रणाली अत्र भवति। भगवद्रामानुजाचार्याणाञ्च न प्रेत्य संज्ञास्तीति भगवती बृहदारण्यकश्रुतिराः। अनेन इदं विज्ञायते, केचन विप्रतिपद्यन्ते मुक्तौ ज्ञानम् अस्ति न वा इत्यत्र, एवञ्च मुक्तौ ज्ञानमस्ति न वा इति विप्रतिपत्तिप्रदर्शनम्। मध्वाचार्यैस्तु एवं विधा विप्रतिपत्तिरत्र प्रादर्शी। मुक्तौ नियामकतया भगवान् अस्ति न वा इति नचिकेतसः प्रश्नस्य आशयः। यद्यपि उपनिषदः वचनं सावकाशं भवति, अस्तीत्येके नायमस्ति इति चेके अनेकधा व्याख्यातुं शक्यते। उपनिषदां ब्रह्मसूत्राणाञ्च नैकानि व्याख्यानानि श्रुतिस्मृत्यनुगुणानि भवितुमर्हन्ति। तस्मात् मुक्तिर्नाम एवं प्रतीयते, तत्र कोऽपि अनुग्राहकः उपास्यः नास्ति। सर्वबन्ध मुक्तिर्हि मुक्तिः। मुक्तेः प्राप्त्यनन्तरमपि वैकुण्ठे वा श्वेतद्वीप अनन्तासने वा यत्र क्वापि जीवो वर्तते तत्रापि भगवतः पूजा कर्तव्या, तत्रापि भगवतः शरणागतिरपेक्षिता इत्युक्तौ इदन्तु अयन्तु संसार एव आपन्नः, कथं मुक्तिशब्देन व्यवहर्तुं शक्यते? तस्मात् मुक्तौ न कोऽपि नियामकतया विद्यते, न केऽपि देवा नियामका भवितुमर्हन्ति, नापि विष्णुः। अयन्तु स्वतन्त्र एव मुक्तौ अवतिष्ठते इति भावना जायते। इमं पूर्वपक्षमवलम्ब्य आहा यमः मुक्तावपि भगवान् विष्णुः स्वोत्तमाः देवाः नियामका एव भवन्ति, अयञ्च जीवः सर्वदापि नियम्यो भवति इति नियम्य नियामक भावस्तु न केवलम् आमुक्तेः अपितु मुक्त्यनन्तरमपि तथैव अवतिष्ठते। तेन च न क्लेशः भवति। इदानीं तु कश्चन क्लेशः भवेत्, यतोहि इदानीं सर्वे जीवाः अविद्या निमग्नाः। अविद्यावस्थायां तु नियम्य नियामक भावे किञ्चन दुःखम् अनुभूयेत, परन्तु यदा ज्ञानं पूर्णतया अभिव्यक्तं भवति मुक्तौ
न केऽपि प्राकृताः दोषाः न विद्यन्ते तस्यामवस्थायाम् उत्तमानां गौरवादरसमर्पणं मनसः आनन्ददायकमेव भवतीति तत्रापि भगवान् नियामकतया विद्यते इत्येवम् अंशः तत्र निरूपितो विद्यते। तदनन्तरं मुक्तः जीवः किं परमात्मना भिन्नः अवतिष्ठते आघोस्वित् अभिन्नो भवति इत्यस्यां विप्रतिपत्तौ आहेयमुपनिषत् यथोदकं शुद्धे शुद्धमासिक्तं तादृगेव भवति। एकस्मिन् पात्रस्थं जलम् अन्यपात्रस्थजलेन साकं यदा सम्मिलितं भवति तदा एकमेव अभवदिति प्रतीयते। न हि जलम् एकीभूतं यतो हि तत्र वृद्धिः दृश्यते। यदि एतत् कुम्भस्थं जलम् अपरकुम्भस्थजलेन एकीभूतं तर्हि वृद्धिः न भवितुमर्हति। प्रतीयते च वृद्धिः प्रामाणिकी अनेन इदं विज्ञायते नूनमपि तत्र ऐक्यं नास्ति इति स्फुटं प्रतीयते। अत एव आह भगवती श्रुतिः तादृगेव भवति न तु स एव भवति। जीव एव ब्रह्म न भवति अपितु ब्रह्म सदृशः भवति। यथा परं ब्रह्म ज्ञानानन्दादिगुणकं तथा जीवोऽपि ज्ञानानन्दादिगुणपूर्णः भवति इति धिया तथा तस्य आशयः विज्ञेयः भवति। अथ च भगवतः तदीयगुणानाञ्च भेदं केचन मन्यन्ते भेदाभेदं परे मन्यन्ते का स्थितिः इत्युक्तौ आह भगवती श्रुतिः यथोदकं दुर्गे वृष्टं पर्वतेषु विधावति एवं धर्मान् पृथक् पश्यन् तानेवानुविधावति। अस्य तु अयमाशयः भगवतः तदीयगुणानाञ्च भेददर्शनं प्रत्यवायजनकम्। न कदापि भगवान् स्वीयैः ज्ञानानन्दादिगुणैः भिन्नो भवितुमर्हति। ये च गुणाः शास्त्रे प्रतीयन्ते भगवतः ते सर्वे गुणाः भगवतः अभिन्ना एव भवन्ति। अथ च जीवब्रह्मणो स्वरूपमपि अस्याम् उपनिषदि सुष्ठु उपवर्णितमस्ति। ऋतं पिबन्तो सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्थे छायातपो ब्रह्मविदो वदन्ति पंचाग्नयो ये च त्रिनाचिकेताः इत्यादिना। एकः कर्मफलभोक्ता भवति अपरस्तु कर्म कुर्वन्नपि न लिप्यते इत्येवमादिक्रमेण भेदकधर्माः अत्र प्रतिपादिताः विद्यन्ते। अस्य विश्रंसमानस्य शरीरस्थस्य देहिनः देहाद्विमुच्यमानस्य किमत्र परिशिष्यते इति प्रश्ने इति नचिकेतसा पृष्टस्य प्रश्नस्य इदं समाधानमभिहितं। भौतिकदेहं परित्यजतः सूक्ष्मं लिङ्गदेहं च त्यजतः स्वरूपशरीरेण अवतिष्ठतः मुक्तस्य किमवशिष्यते किं नियामकतया शिष्यते तत्राह भगवान् यमः एतद्वै तत् यदेतावत् कालपर्यन्तम् अनन्तकल्याणगुणं निर्दोषं चेति ब्रह्मस्वरूपं भवतः उपवर्णितं तदेव नियामकतया आस्ते इति मुक्तामुक्तनियामकत्वरूप महिमा अस्याम् उपनिषदि माध्वभाष्यरीत्या अभिहिता। तदनन्तरं षट्प्रश्नोपनिषत् अथर्ववेदीय पिप्पलादशाखागत ब्राह्मणगा इयमुपनिषत् भवति। प्राचीनभारते विद्याभ्यासक्रमः यथा प्रावर्तत यादृशानां विद्यार्थिनां विद्याप्रादायी विद्यार्थिनामपि शमदमादयो गुणाः गुरुभक्तिः अपेक्षिता इति इमम् उपनिषदम् अधीयानानां जनानां स्फुटं प्रतीयते। तत्र
सुकेशा च भारद्वाजः शैव्यश्च सत्यकामः सौर्यायणी च गार्ग्यः कौसल्यश्च आश्वलायनः भार्गवो वैदर्भिः कबन्धी कात्यायनः सर्वे भगवन्तं पिप्पलादमुपसन्नाः। सर्वे ते ज्ञानिन एव आसन्, अथापि विशेष जिज्ञासया तेषां पिप्पलाद महर्षीणां सविधे समागताः। तेषां मनसि प्रश्नाः आसन्। पिप्पलादो महर्षिः तान् अन्वगृह्णत्, अवदच्च भूय एव तपसा ब्रह्मचर्येण संवत्सरं संवत्स्यत, यथा कामं प्रश्नान् पृच्छत, यदि हवो विज्ञास्यामः सर्वं हवो वक्ष्यामः। अस्य अयमाशयः यद्यपि अन्यान्य गुरुकुले भवद्भिः अधीतं शमदमादयो गुणाः सम्पादिताः स्यान्नाम, अथापि अस्ति अस्माकं श्रुतिस्मृतौ कश्चन नियमः विहितः, नाप्रवक्त्रे नासंवत्सरवासिने प्रब्रूयात् इत्येवमादिक्रमेण। तस्मात् भवतां सौष्ठवं सौशील्यं सर्वमहं परीक्ष्य यदि भवन्तः विद्योपदेशयोग्याः प्रतीयन्ते तदाहं विद्यामनुगृह्णामि। तदापि ये विषया मया ज्ञाताः विद्यन्ते ते स्फुटं निरूप्यन्ते। अज्ञातानां विषयाणां तु अहं स्फुटं ब्रवीमि, एते विषयाः मया न ज्ञाताः इति। इदन्तु भारतीय ऋषीणां सौष्ठवम् आर्जवञ्च विज्ञेयमस्ति। तदनन्तरं प्रथमप्रश्नः, तत्र नैके प्रश्नाः भवन्ति, तत्र द्वित्राः एव विचार्यन्ते। प्राणस्येतद्वशे सर्वं त्रिदिवे यत्प्रतिष्ठितं, यथा मधुकरराजः कमपि देशं परित्यज्य अन्यं देशं गच्छति तदा तत्रत्याः सर्वे तमेव अनुसरन्ति यथा, तथा यदा अस्मिन् देहे मुख्यप्राणः शरीरं परित्यजति तदा देहेन्द्रियाभिमानि देवा सर्वे शरीरमिमं परित्यज्य तमेव अनुसरन्ति। सः मुख्यप्राणः ज्येष्ठश्च श्रेष्ठश्च भवति इति मुख्यप्राणस्य महत्त्वम् अत्र उपवर्णितमस्ति। तत्र प्रश्नान्तरस्य उत्तरं वदन् आह भगवान् पिप्पलादः, आत्मत एष प्राणो जायते। केन प्राणः जायते अयम् इत्युक्तौ आत्मत एष प्राणो जायते। यद्यपि सर्वे देवाः आत्मत एव भवन्ति, परमात्मनः सकाशादेव उत्पद्यन्ते, परन्तु प्रथमा या उत्पत्तिः भवति सा तु चतुर्मुखब्रह्मणः एवं मुख्यप्राणस्य चेति वेदान्तिनाम् आशयः। एवम् अत्र मध्वाचार्यैः व्याख्या प्रणीता विद्यते। अस्यामेव उपनिषदि अन्ते स प्राणमसृजत, प्राणात् श्राद्धां खं वायुः ज्योतिः आपः पृथिवी इन्द्रियं मनः अन्नम् अन्नाद्वीर्यं तपः मंत्राः कर्म लोका लोकेषु नाम च इत्येवमादिक्रमेण षोडशकलः पुरुषः इति षोडशकलाभिमानि देवानां नियामकतया विद्यमानो भगवान् यदा जीवेन सम्यग् विज्ञायते उपास्यते च तदा संसारान्मुक्तिः इति उपवर्णितमस्ति। अथ च तत्र भगवता नारायणेन प्रथमं प्राणः उत्पन्नः इत्यपि विषयः अत्र प्रतिपादितो विद्यते। तदनन्तरम् अथर्ववेदीय शौनकशाखीय बभ्रुशाखा ब्राह्मण संबंधिनीयमुपनिषत् मुण्डकोपनिषत्। अस्यामेव परंपरा कथं प्रावर्तत ऋषिपरंपरा इति विषयः स्फुटं प्रतीयते। ब्रह्मादेवानां प्रथमः सम्बभूव विश्वस्य कर्ता भुवनस्य गोप्ता सब्रह्म विद्यां सर्वविद्याप्रतिष्ठाम् अथर्वाय ज्येष्ठपुत्राय प्राह इति या ऋषिपरंपरा
अस्याः उपनिषदः विद्यते सा स्फुटमत्र अभिहिता विद्यते। आदौ परापरविद्यास्वरूपमुपवर्णितम्। एतत्तु अतीव महत्त्वपूर्णं विद्यते। द्वेवाव विद्ये वेदितव्ये परा चैव अपरा च। तत्रापरा ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः, शिक्षा, व्याकरणम् इत्येवमादिक्रमेण षडङ्गसहिताश्चत्वारः वेदाः अपरविद्याशब्देन कथ्यन्ते। एवं तर्हि पराविद्या का भवितुमर्हति इत्युक्तौ आह भगवती उपनिषत् अथ परा यया तदक्षरमधिगम्यते। यया तत् अक्षरं परं ब्रह्म अधिगम्यते, प्राप्यते, ज्ञायते वा, ब्रह्मप्राप्तिसाधनीभूता या विद्या भवति सा अत्र परविद्याशब्देन अभिहिता। अत्र तु व्याख्यातॄणाम् अस्त्यभिप्रायभेदः। केचन व्याचक्षते वेदाः अपरविद्याशब्देन स्वीकर्तव्याः, परविद्याशब्देन तु उपनिषदः स्वीकर्तव्याः इति केषाञ्चन व्याख्या भवति। परोक्षज्ञानम् अपरविद्याशब्देन ग्राह्यम्, अपरोक्षज्ञानञ्च परविद्याशब्देन स्वीकरणीयम् इत्यपि केचन व्याचक्षते। मध्वाचार्याणां तु अत्र आशयः कश्चन नूत्न एव प्रतीयते। ऋगादीनां सर्वेषामपि अपरविद्याकोटौ प्रवेशः उपनिषदि स्फुटं प्रतीयते। उपनिषदः अपि वेदस्य भागविशेषभूता एव। तस्मात् अत्र प्रतीयमाना परविद्या अन्या भवितुमर्हति। का सा इत्युक्तौ सर्वज्ञतमेन भगवता नारायणेन वेदव्यासरूपं स्वीकृत्य येन च वेदविभागः ब्रह्मसूत्राणि च प्रणीतानि तादृशब्रह्मसूत्राणि यः परविद्याशब्देन उच्यन्ते। मध्वभाष्ये अत्र एवम् अभिहितमस्ति। ऋगादीनां परविद्यात्वमप्यस्ति अपरविद्यात्वमप्यस्ति। कथमिदं विरुद्धम् एकस्य प्रतीयते इत्युक्तौ ऋगाद्याः अपराविद्याः यदा विष्णोर्नवाचकाः ता एव परमा विद्या यदा विष्णोस्तु वाचकाः। अस्य भगवत्पादीयवचनस्य अयमाशयः ऋगाद्याः अपरविद्याः भवन्ति, परविद्या अपि भवन्ति। यथा एकमेव कर्म द्वेधा कथ्यते, सकामं निष्काममिति। यदि भगवतः नारायणस्य प्रीत्यर्थं विष्णुसहस्रनाम पारायणं क्रियते तदा इदं कर्म निष्कामं भवति। ज्ञानजननद्वारा मुक्तिकारणं भवति। यदि आरोग्यप्राप्त्यर्थं वा अन्यान्यलौकिककामनया वा इदम् अनुष्ठीयते तर्हि इदं काम्यं भवति। एवञ्च एकमेव कर्म यथा आशयभेदेन विवक्षाभेदेन काम्यमकाम्यञ्च भवितुमर्हति तथा परापरविद्याव्यवस्था अस्माभिः क्रियते। यदा वेदेषु विद्यमानाः विषयाः केवलं लौकिकसुखप्राप्त्यर्थं स्वीक्रियन्ते, अनुष्ठीयन्ते तदा वेदः अपरविद्याशब्देन व्यवह्रियते। यदा वेदे विद्यमानानां पदानां वर्णानामपि भगवत्परत्वं प्रतीमः तदा सर्वे वेदा यत्पदमामनन्ति तपांसि सर्वाणि च यद्वदन्ति इत्युक्तदिशा सर्वेषां वेदानां भगवत्परत्व अवगमेन अनुसन्धानेन च समग्रोऽपि वेदः परविद्यापि भवितुमर्हति। तदानीं यया तदक्षरमधिगव्यते इति
यल्लक्षणमुक्तं तत् तदानीं वेदे सङ्गच्छते। कदा वेदस्य भगवत्परं त्वं भवति इत्युक्तौ मध्वाचार्यैः एवम् अभिधीयते। झर्भरी तुर्भरी इत्यादि वेदवाक्यम् अस्माकं पुरतः दृश्यते। सर्वोऽपि वेदभागः कर्मपर एव देवतापर एव प्रतीयते। एवञ्च भगवत्परत्वं वेदस्य न कथमपि प्रतीमः। एतादृशां स्थितौ ब्रह्मसूत्रोक्तन्यायसञ्चारः यदा वेदेषु क्रियते तदा वेदाः भगवत्पराः भवन्ति। यदि ब्रह्मसूक्तोक्तन्यायसञ्चारः वेदेषु न क्रियते तर्हि वेदाः अस्माभिः केवलं देवतापराः कर्मपराः इत्येव प्रतीयन्ते। तस्मात् ब्रह्मसूत्रोक्तन्यायानुसन्धाने वेदानां परबोधकत्वेन परविद्यात्वम् अन्यदा तु अपरविद्यात्वम् इति। अथ च ब्रह्मसूत्राणां वेदार्थनिर्णायकत्वेन परत्वमप्यस्ति इत्यपि तत्र उत्तरत्र सूत्रप्रस्थानव्याख्यानावसरे मध्वाचार्यैः परविद्याख्यं चक्रे शास्त्रमनुत्तमम् इति उपवर्णितम्। अथ च अस्याम् उपनिषदि भगवतः जगत्कारणत्वं सम्यक् उपपादितमस्ति। अस्ति तत्रापि काचन विप्रतिपत्तिः। केचन मन्यन्ते भगवान् एव जगदात्मना परिणमत इति। तत्तु न सम्यक् प्रतीयते। कथं परमचेतनं ब्रह्म जडात्मना परिणमते, अस्वतंत्रो भवति, सर्वतः स्वतंत्रः निर्दोषः ज्ञानानन्दस्वरूपी भगवान् कथं वा जडो भवितुमर्हति। तस्मात् तथा प्रतीयमानानाम् उपनिषद्वचनानां वेदवचनानां च कश्चन आशयविशेषः अन्य एव उपपादनीयः, न ह्यापातप्रतीतेव वाक्यार्थो भवितुमर्हति। एवं तर्हि भगवान् कथं कारणं भवितुमर्हति इत्युक्तौ निमित्तकारणमेव भगवान् भवितुमर्हति। नोपादानकारणं न वा विवर्तकारणं। न भगवती जीवजडात्मकमिदं विश्वम् आरोपितम्, नापि भगवान् जीवजडात्मना परिणमते। तदुक्तम् उपनिषदि यथोर्णनाभिसृजते गृह्णते च यथा पृथिव्याम् ओषधयः सम्भवन्ति यथा सतः पुरुषात् केशलोमानि तथाक्षरात् सम्भवतीह विश्वम्। अत्र निदर्शन पर्यालोचने उपादानकारणत्वं प्रतिक्षिप्तं, विवर्तकारणत्वं च प्रतिक्षिप्तं, निमित्तकारणत्वमेव अत्र प्रतिपादितं। यथा ऊर्णनाभिर्जन्तु विशेषः स्वोदरस्थं द्रव्यं बहिर्निष्कास्य स्थापयति तदनन्तरं भिन्नमेव द्रव्यं पुनरपि स्वोदरे निक्षिपति। एवं भगवता नारायणेन स्वीय शरीरे विद्यमाना प्रकृतिः बहिः निक्षिप्यते। सैव महत्तत्व अहंकारतत्वादि रूपेण प्रकृतेः विस्तरणं स एव भगवान् करोति। इयं सृष्टिः कथिता। अन्ते सर्वमपीदं विश्वं प्रकृतौ विलाप्य संक्षिप्य प्रकृतिं पुनरपि स्वीयोदरे निक्षिपति। अनेन इदं स्फुटं प्रतीयते न ऊर्णनाभिः स्वोदरस्थपदार्थविशेषो भवति, स्वोदरस्थपदार्थविशेषात्मना परिणमते, किन्तु स पदार्थः भिन्न एव। तद्वत् भगवच्छरीरात् यः भागः प्रकृत्यात्मकः बहिर्निक्षिप्तः स तु भगवता भिन्न एव, न भगवान् तदात्मना परिणमते इति परिणामवादः प्रतिक्षिप्तः। अथ च अन्यः विषयः यथा पृथिव्यां यथोर्णनाभिः इत्यनेनैव दृष्टान्तेन यथा ऊर्णनाभौ स्वोदरस्थः पदार्थविशेषः नारोपितः प्रतीयते, अनेन विवर्तवादः प्रतिक्षिप्तः।
अथ च जगतः कारणं भवन् परमात्मा कथं कारणं भवति? अत्र विविधं जगत् तारतम्योपेतं दृश्यते, किं तत्र भगवतः अपि अनेन दोषः भवति इत्युक्तौ न कोऽपि दोषः भगवतः भवति। यतोहि यथा पृथिव्याम् ओषधयः सम्भवन्ति, पृथिव्यां भिन्ना ओषधयः भवन्ति, तत्र एका पृथिवी एकमेव जलं, तथापि फले व्यत्ययस्तु बीजयोग्यता निबन्धनः। तद्वत् जीवानां यः स्वभावः अनादिकालतोऽपि भिन्न भिन्न एव विद्यते, या च भिन्ना योग्यता भवति तदानुगुण्येनैव जीवानां वृद्धिः सृष्टौ भविष्यति। अतः परमात्मनः वैषम्यादयो दोषा न भवितुमर्हन्ति। अस्य सृष्टेः कर्ता भगवान्, अनया सृष्ट्या किमपि प्रयोजनं भगवतः विद्यते न वा? यदि प्रयोजनं नास्ति तर्हि प्रयोजनमनुद्दिश्य न मन्दोऽपि प्रवर्तते इति न्यायेन न प्रवर्तेत, प्रवर्तते च तेन तस्य किमपि प्रयोजनं विद्यते इति प्रतीयते। यदि प्रयोजनम् एतावत्कालपर्यन्तम् अप्राप्तमेव किमपि भवति तर्हि सः अपूर्णः सम्पन्नः। तत्र उत्तरमाह भगवती श्रुतिः, यथा सतः पुरुषात् केशलोमानि। आरोग्यवतः आरोग्यसम्पन्नस्य निरोगवतः पुरुषस्य अनायासेनैव यथा केशलोमादीनाम् उत्पत्तिर्भवति तथा भगवतः इयं विसृष्टिः भवति। यत्र क्रियायाः आयाससाध्यत्वं भवति तत्रैव हि फलापेक्षा भवति। इयञ्च सृष्टिः भगवता क्रियमाणा अनायासेन भवति इति धिया तस्य प्रयोजनापेक्षा नास्ति। प्रयोजनम् अननुसन्धाय कर्म कुर्वाणाः महान्तः नैके ऋषयः आचार्यपुरुषाः दृश्यन्ते एव। तस्मात् प्रयोजनरहितापि प्रवृत्तिः शिष्टानां विशिष्टानां साधूनां करुणावतां सर्वदापि भवितुमर्हति। स तु करुणासागर इति सर्वं समञ्जसं भवति। अस्यामेव उपनिषदि यः सर्वज्ञः स सर्वविदित्यादिना भगवतः निरवधिकसार्वज्ञादयो गुणाः उपवर्णिताः। द्वासुपर्णा सुजासखाया इत्यादि मन्त्रे तु सुपर्णाविव एकस्मिन्नेव देहे जीवब्रह्माणो भवतः, परन्तु जीवः स्वीयं कर्मफलमत्ति अनश्नन्नेव भगवान् अपि चाकशीति सर्वदा प्रकाशत इति तस्य स्वरूपम् उपवर्णितमस्ति। कर्माणि विज्ञानमयश्च आत्मा परेव्ये सर्व एकी भवन्ति। तत्र एकीभावो नाम कीदृशः इत्युक्तौ मध्वाचार्यैः एवम् अभिधीयते, न जीवः स्वीयं जीवत्वं परित्यज्य परमात्मा भवति, अपितु जीवभावमविहायैव परमात्मना साकं श्वेतद्वीपानन्तासन वैकुण्ठादौ तिष्ठति। तेन साकम् एकस्मिन् प्रदेशे विद्यत इति धिया एकीभावं श्रुतिर्ब्रवीति। एकीभवन्ति इति श्रुतेः अयमेवार्थः। गोष्ठे गावः एकीभूताः, अस्मिन् ग्रामे विप्राः एकीभूताः इत्यादि वचनानां यः आशयविशेषः उपवर्णते तथैव इयमपि श्रुतिः व्याख्येया भवितुमर्हति। तस्मात् जीवत्वं ब्रह्मत्वं कदापि त्यक्तुं न शक्यते। जीवः जीव एव अवतिष्ठते, मुक्तावपि ब्रह्म ब्रह्मैव तिष्ठते। एवञ्च ब्रह्मणा साकं जीवस्य स्थितेः विद्यमानत्वात् तस्याः एकीभावशब्देन व्यवहारः उपनिषदि भवति। तत्र इदमपि रहस्यम् उद्घाटितमस्ति। यथा नद्यस्यन्दमानाः समुद्रं प्राप्य अस्तं गच्छन्ति नामरूपे विहाय इत्याह भगवती श्रुतिः। अस्याः
अनेकधा अर्थः कर्तुं शक्यते। गङ्गादयो नद्यः समुद्रे सम्मिलिताः स्वीयं रूपं नाम च त्यजन्ति इत्यर्थः अत्र प्रतीयते। अत्र तु एवमपि छेदः कर्तुं शक्यते इत्याहुर्मध्वाचार्याः। नामरूपे अविहाय स्वीयं नामरूपञ्च न त्यजन्ति। यथा गोष्ठे गावः एकीभवन्ति, सर्वेषां गवां तत्र सम्मिलनेपि तत्तद्व्यक्तित्वं प्रातिस्विकरूपत्वं यथा न तत्र परित्यक्तं, तद्वत् एकस्मिन्नेव वैकुण्ठे विद्यमानानां जीवानां स्वीयं रूपं नैव परित्यक्तं भवति। एवञ्च यथा तत्र आचार्यैः पुराणानां व्याख्यानमपि पुराणवाक्यान्यपि अस्मिन्नर्थे उदाहृतानि सन्ति। भगवान् सूर्यः मधुरं जलं ददाति। सागरे सम्मिलिता भवन्ति नद्यः, ताभ्यः नदीभ्यः सकाशात् जलं स्वीकृत्य संरक्ष्य पुनरपि सूर्यः ददाति। एवञ्च समुद्रे सम्मिलिता अपि नद्यः स्वीयं रूपं न परित्यजन्ति इति पुराणवचनं वेदव्यास गुरोः स्फुटं प्रतीयत इति। तस्मात् नामरूपात् विमुक्तः इति वाक्यस्यापि मध्वाचार्यैः विमुक्तः इत्यस्य अमुक्तः इत्यर्थः क्रियते। नामरूपात् विमुक्तः इत्यस्य अमुक्तः इत्यर्थः। नामरूपे अविहाय स्वीयनामरूपवानेव जीवः मुक्तौ अवतिष्ठते। सः कीदृशो जीवः भवति तथैव तत्र विद्यते मुक्तौ। स्वीयं रूपं नैव परित्यज्यते, ब्रह्मभावं नाप्नोति इत्याशयः तत्र उपवर्णितः विद्यते। तदनन्तरं माण्डूक्योपनिषत् मण्डूकरूपेण वरुणेन उपदिष्टा इयमुपनिषत् अथर्ववेदीय सैन्धवायन शाखा ब्राह्मणगता प्रतीयते। आदौ ओमित्येतदक्षरमिदं सर्वम् इति ओङ्कारस्य अकारोकार मकार समूहात्मकस्य समुदायात्मकस्य महत्त्वम् उपवर्णितमस्ति। अवस्थात्रयप्रवर्तकत्वरूपमहिमा भगवतः ओङ्कारेण उपवर्णितः अत्र मध्वाचार्यैः स्वीयभाष्ये उपवर्णितोऽस्ति। आ उ मा इत्यत्र भगवतस्त्रीणि रूपाणि प्रतीयन्ते। विश्व तैजस प्राज्ञरूपाणि। विश्वः एकोनविंशतिमुखः भगवान् जाग्रदवस्थाप्रवर्तको भवति। स तु दक्षिणाक्षिणि विद्यमानः जाग्रदवस्थायां समेषां पदार्थानां ज्ञानं जीवस्य प्रददाति अनुगृह्णाति। स एव कंठदेशस्थः वासनामयपदार्थान् जीवस्य प्रज्ञापयन् स्वप्नं निर्माति। स्वप्नावस्थायां जीवः तदा तैजसरूपिणा भगवता अनुवर्तमानः अनुगृह्यमानः वरीवर्तते। तदनन्तरं गाढनिद्रां प्राप्नोति। सा च सुषुप्तिः इति कथ्यते। तस्याम् अवस्थायां तु प्राज्ञरूपिणा हरिणा जीवः नियम्यो भवति। तदनन्तरञ्च तुर्यरूपेण मुक्तौ भगवतः नियामकतया आस्ते इत्येवं क्रमेण ओङ्कारस्य महत्त्वमत्र सुष्ठु उपवर्णितमस्ति। अत्रैव सृष्टिस्वरूपविषयेपि बहु व्याख्यानं व्यधायि। विभूतिं प्रसवन्त्वन्ये मन्यन्ते सृष्टिचिन्तकाः स्वप्नमायासरूपेति सृष्टिरन्यैर्विकल्पिता। इदं प्रसवं विभूतिं विविधात्मना भूतिं परिणामं केचन मन्यन्ते सृष्टिचिन्तकाः। परन्तु भगवती उपनिषत् इदं स्वस्य आशयमिति नैव कथयति।
अन्ये केचन वदन्ति स्वप्नमायास्वरूपेति। स्वप्ने यथा पदार्थाः प्रतीयन्ते ऐन्द्रजालिकस्य प्रतिभया मायया यथा अविद्यमाना एव अर्थाः प्रतीयन्ते तथा जगति प्रतीयमाना अपि अर्थाः मिथ्येव भवितुमर्हन्ति इति केचन व्याचक्षते। अत्राह भगवती सृष्टिरन्यैर्विकल्पिता, अन्यैर्विकल्पिता नाम सृष्टिस्वरूपं सम्यक् अभिज्ञायैव केचन एवं व्याचक्षते। तर्हि भगवान् न जगदात्मना परिणमते न वा इदं विवर्तभूतं चेत् कोत्र सृष्टा कथं सृष्टिरभवत् इत्युक्तौ इच्छामात्रं प्रभो सृष्टिः इति सृष्टौ विनिश्चिताः। इयञ्च प्रभो सृष्टिः इच्छामात्रं, यदा सः इच्छति तदा सृष्टिर्भविष्यति। एवञ्च भगवतः निमित्तकारणत्वम् अत्र उपवर्णितं भवति। तत्रापि अस्ति विप्रतिपत्तिः। किमर्थं सः सृजति विश्वं, किं भोगार्थम् अथ क्रीडार्थम् इत्युक्तौ भोगार्थं सृष्टिरित्यन्ये। यथा अस्माभिः पाकः क्रियते तावत्पर्यन्तं क्षुधा बाधते, एवञ्च क्षुन्निवृत्त्यर्थम् आनन्दावाप्त्यर्थं पाकः क्रियते, तथा भगवता क्रियमाणापि सृष्टिः स्वस्य भोगार्थम् इति केचन मन्यन्ते। अपरे व्याचक्षते क्रीडार्थं। यथा राज्ञः कन्दुकक्रीडया आनन्दो भवति तथा भगवतोऽपि आनन्दार्थम् इयं सृष्टिः क्रियते इति व्याचक्षते। परन्तु श्रुतिराह भगवती देवस्येष स्वभावोऽयम्। इयञ्च सृष्टिः भगवतः स्वभावभूता। या च क्रिया स्वाभाविकी भवति तत्र प्रयोजनप्रश्नः नावतरति। एवञ्च भगवता क्रियमाणा इयं विसृष्टिः केवलं स्वाभाविकी ज्ञानबलक्रिया च इति श्रुत्यानुगुण्येन भगवता क्रियमाणा इयं सृष्टिः पारमार्थिकी स्वाभाविकी च भवितुमर्हति। नानया सृष्ट्या भगवतः किमपि प्रयोजनं प्रतीमः, यतो हि आप्तकामस्य का स्पृहा। स तु आप्तकामः नित्यतृप्तः नित्यपरिपूर्णः। एवं विधस्य भगवतः अनया सृष्ट्या किं प्रयोजनं व्याख्यातुं शक्यते। अतः न किमपि प्रयोजनम् इत्येवं सृष्टिस्वरूपं भगवतः महत्त्वञ्च अत्र उपवर्णितमस्ति। एतदनन्तरं सप्तमी भवति तैत्तिरीय उपनिषत्। कृष्णयजुर्वेदीय तैत्तिरीय शाखागत ब्राह्मणेकदेशभूता इयम् उपनिषत्। पंचरूपात्मकः भगवान् इह प्रतिपादितो विद्यते। वल्लीत्रयम् अत्र प्रतीमः। तत्र गुरुकुलवासं परिसमाप्य ये विद्यार्थिनः गृहं जिगमिषवः गार्हस्थ्यं स्वीकर्तुम् अभिलषन्ति तेषां कृते सार्वकालिकः कश्चन उपदेशः ऋषिभिर्विहितः प्रतीयते। वेदमनूच्य आचार्यः अन्तेवासिनमनुशास्ति सत्यं वद धर्मं चर। येषां गुणानाम् अनुष्ठानेन समाजे सर्वदापि शान्तिः तुष्टिः पुष्टिः भवितुमर्हति। तादृशा गुणाः सर्वैरपि सर्वदा सर्वस्मिन्नपि काले सर्वत्रापि प्रदेशे अनुसर्तव्याः अनुसन्धेयाः इति भगवती श्रुतिः आदिशति। अत्र मध्वाचार्यैः उक्तं यश्च ज्ञानी भवति तस्य इदं कर्तव्यमस्ति अज्ञानिनां ज्ञानप्रदानरूपं। विद्यार्थे वसतीच्छया आगतं नेति न ब्रूयात् तदेतद्विदुषो व्रतम्। यः विद्वान् भवति मम अवकाशो नास्ति भवतः पाठयितुम् अहं तु सर्वदा कार्यमग्नोऽस्मि इति न कदाचित् वक्तव्यम्। विद्यार्थिनां कृते सर्वदापि विद्या प्रदेया। अनेन च भगवतः विशिष्टा पूजा कृता भवति। पाठप्रवचनादिरूपकर्मणा भगवान् नितान्तं तुष्यति।
स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः तद्धि तपस्तद्धि तपः इति भगवती श्रुतिः स्वाध्याय प्रवचने अतीव सुष्ठु कर्तव्ये सर्वैरपि कर्तव्ये अधिकारिभिः इति अत्र प्रतिपादितं पश्यामः। ब्रह्मवल्याम् अन्नमयादि पञ्चरूपाणि निर्दिष्टानि। तत्र अन्नमयादयः शब्दाः कोशे कोशान्तर्गते जीवे जीवान्तर्गते परब्रह्मणि एते शब्दाः भवितुमर्हन्ति इति मध्वाचार्याणाम् अभिप्रायविशेषो विद्यते। नारायण वासुदेव संकर्षण प्रद्युम्नानिरुद्धरूपाणि पञ्चकोशेषु स्थित्वा जीवस्य अनुग्राहका भवन्ति इति मध्वाचार्यैः अत्र उपवर्णितमस्ति। अन्नमयादीनां पञ्चानामपि कोशत्वं केचन मन्वते। तत्र विज्ञानमयः जीवः आनन्दमयस्तु भगवान् नारायणः इत्यपि केचन व्याचक्षते। मध्वाचार्यास्तु अन्नमयादयः पञ्च अपि भगवतः नारायणस्य प्रादुर्भावभूताः पञ्चरूपाण्येव इह प्रतिपादितानि इति व्याचक्षते। इतः परम् ऐतरेयोपनिषत् ऋग्वेदीय आश्वलायन शाखागत ऐतरेय ब्राह्मणेकदेशभूतयेम उपनिषत् मध्वाचार्यैः अस्याः उपनिषदः ऋष्यादिकम् आदौ उपवर्णितमस्ति। प्रादुर्बभूव भगवांस्तपसेतरेयाः इत्येवमादिक्रमेण अस्य अर्थस्तु भगवान् नारायण एव ऐतरेयनाम्ना अवततार महिदासनाम्ना अवततार। यदा सः यज्ञशालायां चतुर्मुख ब्रह्मादिदेवान् प्रति तत्त्वमुपदिदेश तदेव हि तत्त्वम् ऐतरेय उपनिषदि प्रतीयमानमस्ति। एवञ्च भगवान् नारायण एव इमाम् उपनिषदं व्याजहार स्वीचकार च चतुर्मुखः। तदनन्तरम् अन्ये ऋषयः अत्र नैके भवन्ति। अस्याम् उपनिषदि स्वयं भगवती श्रुतिः सर्वे शब्दाः योगवृत्त्या भगवति नारायणे प्रवर्तन्ते इति प्रतिपादितमस्ति। अन्यान्य उपनिषदि अविद्यमानः कश्चन अपूर्वो विषयः अत्र विद्यते। वसिष्ठ विश्वामित्रादिशब्दानां भगवति नारायणे समन्वयः उपनिषदि एव विहितो विद्यते। वसिष्ठ इति नाम न केवलम् अरुन्धतीपतेः भवितुमर्हति अपितु भगवतो नारायणस्यैव। कुतः सः वसिष्ठः इत्युक्ते वसताम् उत्तमः अतः वसिष्ठः। ये ये वसन्ति अस्मिन् जगति तेषु सर्वेष्वपि उत्तमो भवति नारायणः अतः सः वसिष्ठः। विश्वामित्रः स एव विश्वामित्रशब्देनापि व्यपदिश्यते। कुतः विश्वस्य मित्रं यः विश्वस्य मित्रं भवति सः विश्वामित्रः। अन्ये जीवाः येषां केषाञ्चन क्वचन मित्रा भवन्ति क्वचित् अमित्राण्यपि भवितुमर्हन्ति। परन्तु भगवान् नारायणस्तु सर्वेषां सर्वदापि मित्र एव भवितुमर्हति इति धिया सः विश्वामित्रः इति सर्वेषां शब्दानां भगवति नारायणे समन्वयः उपनिषदि विहितो विद्यते। तत्र सर्वे वेदाः सर्वे घोषाः एकैव व्याहृतिः प्राण इत्येव विद्यात् प्राणरुच इत्येव विद्यात् इति इयं श्रुतिः स्फुटं सकलशब्दानां नारायणपरत्वं प्रतिपादयति। एवञ्च सर्वे शब्दाः सर्वे घोषाः लौकिका वैदिकाश्च शब्दाः भगवतः नारायणस्य माहात्म्यं प्रतिपादयन्तीति मध्वाचार्यैः स्वीये व्याख्याने उपवर्णितमस्ति।
भगवान् अनन्तकल्याणगुणः कुतः अनन्तशब्दवाच्यत्वात् यतः सकलशब्दैः वाच्यः अतः तत्तच्छब्दप्रतिपादितगुणस्वामित्वात् गुणवत्वात्। एवं तर्हि दोषवाचकानां शब्दानां समन्वयः कथम्? गुणवाचकशब्दानां समन्वयः सुकरः। गुणप्रतिपादकशब्दाः ज्ञानानन्दादिगुणान् वदन्ति, ज्ञानानन्दादयो गुणाः भगवति विद्यन्ते इति सः तैः शब्दैः वाच्यो भवितुमर्हति। परन्तु मुग्धः, अज्ञः, बद्धः, दुःखी इत्यादि शब्दैः विष्णुः कथं प्रतिपाद्यते इत्युक्तौ मध्वाचार्यैः उपवर्णितं स्वातन्त्र्यमत्र प्रवृत्तिनिमित्तं। शब्दसमन्वयार्थं प्रवृत्तिनिमित्तं द्विविधं भवितुमर्हति। तद्गतत्वं स्वातन्त्र्यं चेति। गुणवाचकशब्दानां तु तद्गतत्वेन समन्वयः कार्यः, दोषवाचकशब्दानां तु स्वामित्वेन समन्वयः कार्यः। एवञ्च भगवान् अज्ञानप्रदत्वात् अज्ञः इति वक्तुं शक्यते, बन्धनप्रदत्वात् बद्धः इति वक्तुं शक्यते, व्यवहर्तुं शक्यते, दुःखप्रदातृत्वात् दुःखी इत्यपि व्यवहर्तुं शक्यते। यदि भगवति साक्षात् दुःखम् अङ्गीक्रियते तदैव हि दोषः, तथा न क्रियते अस्माभिः। येषां शब्दानां समन्वयेन भगवतः गुण एव अस्माभिः उपवर्णितो भवति, विज्ञातो भवति, तर्हि सकलशब्दानां समन्वयः अवश्यं कर्तव्य एवेति मध्वाचार्याणाम् आशयः विद्यते। अन्ते अथ खल्वियं वाक् दैवी वीणा भवति इति, इयं वीणा वागीन्द्रिय प्रवृत्तिः वीणा इव भवति। वीणायाः यः चालको भवति सः यदि विद्वान् भवति तर्हि वीणा सुस्वरमेव स्फुटम् अभिव्यञ्जयति। तथा अस्यापि वागीन्द्रियस्य देवा एव विषय अभिव्यञ्जकाः भवन्ति। तस्मात् न कदापि जीवेन अहङ्कारिणा भाव्यमिति भगवती श्रुतिः निरहङ्कारजीवनं सर्वेषां साधकानां प्रतिपादयति। इतः परं छान्दोग्योपनिषत् सामवेदीय ताण्डिशाखागत छान्दोग्य ब्राह्मण गतेयमुपनिषत् ओमित्येतदक्षरमुद्गीतमुपासीत इति ओङ्कारवाच्यस्य अक्षरस्य महिमा अत्र उपवर्णिता विद्यते। सर्वं खल्विदं ब्रह्म वाचारम्भणं विकारो नामधेयम् एकमेव अद्वितीयं तत्त्वमसि इत्यादि प्रधानवचनानि अस्यामेव उपनिषदि भवन्ति। सर्वं खल्विदं ब्रह्म इत्यस्य सर्वमपि परब्रह्मणः अधीनम् इत्यर्थः। वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् इति वचनं परिणाम्युपादानकारणत्वं ब्रवीतीति केषाञ्चन आशयो विद्यते। मध्वाचार्यास्तु अन्यथैव एतं वचनं व्याचक्षते। तेषाम् आशयस्तु संस्कृतभाषा नित्या, अन्या भाषा अनित्या। वाचारम्भणं केवलं वाचा व्यवह्रियते, कैट् मैट् रैट् इत्येवमादिक्रमेण। शब्दार्थयोः कश्चन स्वारसिकः स्वाभाविकः सम्बन्धः अन्यभाषासु नास्ति। एवं तर्हि का भाषा अनादिनित्या? मृत्तिका इत्येव सत्यम्। या च संस्कृतभाषा इदानीं देवभाषेति गीयते सा पुनरनादिनित्या इति अस्य वाक्यस्य वाक्यार्थं मध्वाचार्याः निरूपयन्ति। एकमेव अद्वितीयं ब्रह्म, एकमेव अद्वितीयमित्यस्य स्वगुणक्रियादिभिः अभिन्नं स्वसमान अधिकरहितम् अनन्तकल्याणगुणं ब्रह्म इत्यर्थः। तत्त्वमसि इत्यस्य तत्सदृशः त्वमसि। भगवान् अनन्तकल्याणगुणपरिपूर्णः, जीवोप यथायोग्यकल्याणगुणपरिपूर्णः। भगवति आनन्त्यमस्ति, जीवे तु आनन्त्यं नास्ति, मितिरस्ति। एवञ्च सः अमितकल्याणगुणः, जीवस्तु मितकल्याणगुणः। सोऽपि ज्ञानानन्दादिमान्, एषः जीवोऽपि ज्ञानानन्दादिमान्। एवं सादृश्यम् अनुसन्धाय भगवती श्रुतिः तत्त्वमसि इत्याह। ततः परं
दशमी उपनिषत् भवति बृहदारण्यकोपनिषत् शुक्लयजुर्वेदीय काण्वशाखागत शतपथब्राह्मण अन्तिमभागभूतेयम् उपनिषत् भवति। अत्र नारायणो देवता चतुर्मुख सूर्य याज्ञवल्क्य कण्वाः ऋषयः अश्वमेध यज्ञे यः मेध्याश्वो भवति तत्र विचिन्तनीयानि भगवद्रूपाणि मध्वाचार्यैः भाष्ये अत्र निरूपितानि सन्ति। इयञ्च व्याख्या अत्यन्तम् अपूर्वा विद्यते उपनिषदः आचार्यपादैः प्रणीतः। अन्यापि कथा अस्याम् उपनिषदि श्रूयते। देवाः दैत्याः मानवाश्च चतुर्मुखब्रह्मणसमीपे समागमन् अपृच्छंश्च विद्यामुपदेष्टुं भगवान् चतुर्मुख उपदिदेश द इत्येकमक्षरम् अपृच्छच्च तान् किं विज्ञातं किं रहस्यं विज्ञातं भवद्भिः मदीय उपदेशस्य इति। सर्वे अवदन् विज्ञातमेव रहस्यमस्माभिः। देवा अवदन् अस्ति अस्माकं सम्पत्तिः विद्या प्रतिभा सर्वमपि भवता भगवता च प्रदत्तमस्ति, परन्तु दमः सम्पादनीयः इति भगवता इदानीम् उपदिष्टमस्ति। सुष्ठु अवगतमित्याह भगवान् चतुर्मुखः। दैत्या अवदन् अस्माभिरपि भवदीय उपदेशः अवगतः। द नाम दया कर्तव्या, वयं तु प्रकृत्या कठिनाः कटुस्वभावाः, तस्मात् सर्वत्र दया कर्तव्या इति भवता उपदिष्टमस्ति। तदनन्तरं मानवा अवदन् अस्माकं तु उपदेशः अयं भवति दानं कर्तव्यमिति। वयं तु सर्वदापि कृपणाः लोभिनः, तस्मात् लोभस्त्याज्यः, सर्वेषाम् उपकारः कर्तव्यः इति भवता उपदिष्टमस्ति इति। अहं ब्रह्मास्मि इत्यपि वचनमत्र प्रतीयते। अहं नाम मध्वाचार्याणां व्याख्यानानुगुण्येन हा आ हा हा नाम हेयं त्याज्यं, ब्रह्म तु केनापि कदापि न त्याज्यमिति अहं। ब्रह्म अनन्तकल्याणगुणपरिपूर्णत्वात् ब्रह्म अस्मि, नित्यं विद्यमानत्वात् अस्मि। एवञ्च अहं ब्रह्मास्मि इति वचनं ब्रह्मणः गुणान् अभिदधाति। न प्रेत्यसंज्ञास्ति इत्युक्तौ मुक्तस्य ज्ञानम् अन्येषां जीवानां न भवति इति अस्य आशयविशेषः मध्वाचार्यैः उपवर्णितो विद्यते। एवं दशोपनिषदां मध्वाचार्यैः व्याख्या अपूर्वा प्रणीता विद्यते। तदीय व्याख्यानानुगुण्येन दशोपनिषदां मध्ये विद्यमानाः केचन श्लोकाः केचनैव विषयाः मया अत्र निरूपिताः सन्ति इति शम्। आचार्यमहाभागाः नागसम्पिगे नाम्ना प्रसिद्धाः अत्यन्तं सौलभ्ययुक्ताः सन्तः अस्माकं प्रार्थनाम् अङ्गीकृत्य यदवधि दशानामपि उपनिषदां संक्षेपेण अपि तु बहु स्पष्टतया मध्वाचार्यैः उपदिष्टप्रकारेण द्वैतवेदान्तानुसारं सम्यक् विवृतवन्तः इत्यस्मात् कारणात् वयं भवतां धन्यवादान् प्रणामांश्च समर्पयामः। एवमेव अग्रेतनकालेपि यदा कदापि अस्माकं भवतां सकाशात् जिज्ञासा भवेत् तत्समये अवश्यम् एवमेव उपकुर्युः इति वयं विश्वसिमः, प्रार्थयामश्च। इदानीं भवद्भिः यथा उक्तप्रबन्धमध्ये तत्र याः काश्चन अस्माकं जिज्ञासाः तेषां विषयेपि किञ्चित् पृच्छा क्रियते ज्ञानायैव। भवन्तः तद्विषये स्पष्टीकारं यच्छन्तु इति प्रार्थये। तत्र पूर्वमेवं पृष्टव्यमस्ति। यथोर्णनाभिः सृजते गृह्णते च इति श्रुतिविवरणावसरे भवद्भिः सृष्टिप्रक्रियायां भगवतः केवलं निमित्तकारणत्वम् अस्ति, उपादानकारणत्वं वा विवृत्तिकारणत्वं वा नास्ति इति प्रतिपादितं भवद्भिः। तत्र ऊर्णनाभिविषये तु सम्यक् भवद्भिः विवृतं। पृथिव्याम् ओषधयः इत्यत्र पृथिव्याः ओषधयः इति नोक्तं, पृथिव्याम् ओषधयः सम्भवन्ति इत्युक्तं। तत्र कारणं किं ज्ञायते तत्र
अचेतनात् चेतनोत्पत्तिः इति न भवति वा इति प्रश्नः। औषधीनां जीवत्वं सर्वैः अङ्गीक्रियते, आयुर्वेदादिष्वपि अङ्गीक्रियते, औषधेत्रायस्वैनम् इत्यादिषु श्रुतिष्वपि तेषां मध्ये यद्यपि स्वल्पा भवति, अप्राणिमत्सु स्वल्पा सा प्राणिमत्सु ततोऽधिका इत्यादि अस्ति, पृथिव्यास्तावत् अचेतनत्वं सर्वसम्प्रतिपन्नमेव अस्ति। तर्हि अचेतनात् चेतनोत्पत्तिः इति कुतो न स्यात् इति किञ्चित् विवृण्वन्तु। अवश्यम्। आचार्याणां तु एवमाशयो वरीवर्ति, सर्वत्रापि अचेतनादेव अचेतनस्य उत्पत्तिः, चेतनादेव चेतनस्य उत्पत्तिः। एवञ्च ओषधिः नाम तत्र द्वितयमस्ति। ओषधीनां शरीरं तत्र जीवः, एवञ्च पृथिव्यां जीवः स्वीयकर्मानुसारेण आगमिष्यति, ओषधिषु तिष्ठति। तत्र ओषधिशरीरं प्रति पृथिव्याः उपादानकारणत्वमस्ति। जीवस्तु अनादिनित्य एव भवति, तस्मात् शरीरं प्रत्येव पृथिव्याः कारणत्वं, तच्च कारणत्वं शरीरं प्रत्येव, न तु जीवं प्रति। जीवस्तु अनादिनित्य एव, तस्मात् जीवं प्रति कारणत्वं पृथिव्याः विद्यते इति वक्तुं नैव शक्यते। तर्हि पृथिव्याः कारणत्वं कियदंशे इत्युक्तौ शरीरनिर्माण अंशे। शरीरस्तु अचेतन एव, एवञ्च अचेतनं प्रति अचेतनं कारणं, चेतनं प्रति चेतनं कारणम्। ओषधि प्रविष्टो जीवः मातृशरीरद्वारा पितृशरीरद्वारा मातृशरीरं प्रविष्टः, तत्र शरीरं लभते इति तु विज्ञातैव प्रक्रिया भवति। एवञ्च तत्रापि कस्य कारणत्वम् आयातं? जीवोत्पत्तौ जीवस्यैव कारणत्वं, जडं प्रति जडस्य कारणत्वम् इति तु व्यवस्था। अपि तर्हि पूर्व उदाहरणे, ऊर्णनाभ्युदाहरणे, ऊर्णनाभिर्नाम जन्तुविशेषः स्वशरीरात् किञ्चित् द्रव्यं बहिः निष्कासयति, पुनः गृह्णाति। तत्र जीवस्य सम्भावनैव नास्ति। यद्द्रव्यं बहिः निःसृतं पुनः अन्तः स्वीकृतं च अचेतनमेव अस्ति। तत्रापि ऊर्णनाभिशब्देन तर्हि ऊर्णनाभिशरीरं गृह्यते इति भवद्भिरुच्यते वा? यथा ऊर्णनाभिसृजते इत्येव कर्तृत्वं प्रथमान्तत्वं तत्र विद्यते। एवम् अस्य तु एवमाशयः उपवर्णितो विद्यते। यथा ऊर्णनाभिः स्वोदरस्थं पदार्थम् अन्यत्र निक्षिपति, तस्मिन्नेव अंशे इदम् उदाहरणतया स्वीकर्तव्यम्। एवञ्च स्वोदरस्थं वस्तु स्वतः भिन्नमेव इत्यस्मिन् अंशे इदं निदर्शनरूपेण उक्तमस्ति। अथ च प्रकृतिशब्देन न केवलम् अस्माभिः जडप्रकृति स्वीक्रियते, प्रकृत्यभिमानिनी रमा, तदनन्तरं सर्वेषां 24 तत्त्वानामपि अभिमानिभूताः देवाः अभिमानिन्यायेन स्वीक्रियन्ते। एवञ्च केवलमचेतनं सृष्टम् इति नैव अङ्गीकुर्मः वयं। तत्र मध्वाचार्यैः आकाशाधिकरणे एवम् अभिहितमस्ति, चतुर्णां जनिर्भविष्यति। आत्मन आकाशसम्भूतः इत्यत्र प्रथमं जडाकाशस्य उत्पत्तिः, तदनन्तरं तदभिमानिदेवस्य विनायकस्य उत्पत्तिः। विनायकस्य उत्पत्तिर्नाम तस्य शरीर उत्पत्तिः। शरीरे इदं मदीयं शरीरमित्यभिमानः। तदनन्तरं विनायके नियामकतया भगवतः विश्वनामकस्य रूपस्य अभिव्यक्तिः। एवं सर्वत्रापि उपनिषदि यत्र यत्र उत्पत्ति श्रूयते तत्र तत्र चतुर्नामोत्पत्तिः स्वीकर्तव्या इति मध्वाचार्यैः निरूपितमस्ति। एवञ्च ऊर्णनाभिदेहगतः कश्चन भागविशेषः उत्तरत्र अन्यत्र निहितः, स एव अन्ते पुनरपि कुक्षौ निविष्टः इत्युक्तौ तत्र भगवतः बुद्धिपूर्वककारणत्वम्, ऊर्णनाभेः बुद्धिपूर्वककारणत्वम् इत्यंशे इदम् उदाहरणं स्वीकर्तव्यम्। तर्हि तृतीयेऽपि दृष्टान्ते एतत् किञ्चित् विवरणीयं। यथा सतः पुरुषात् केशलोमानि इत्यत्र
मृता वा एषा त्वगमेध्या यत्केशश्मश्रु इति श्रुतौ विद्यते। मृता या त्वग् विद्यते तत्तु सोमयागप्रकरणे दीक्षितस्य वपनविधिसमये एतदुक्तम् अस्ति। दीक्षितस्तावत् वपनं कुर्यात् पूर्वं कुतः इत्युक्ते मृता वा एषा त्वग् अमेध्या यत्केशश्मश्रु मृतामेव त्वचममेध्यामपहत्य यज्ञियो भूत्वा मेधमुपैति इति श्रुतिर्विद्यते। तर्हि तत्रापि किमुक्तं भवति, यतः त्रयाणामपि अन्तिमपादेन तथा अक्षरात् सम्भवति इह विश्वम् इत्यस्ति। अक्षरात् इत्यत्र एतदपि प्रष्टव्यं भवति, यदि भवद्भिः प्रकृतिशब्देन रमा उच्यते इति आशयः, तर्हि अक्षरशब्देन रमा अपि वाच्या स्यात्। अवश्यम् अस्मत् सिद्धान्ते अक्षरशब्देन जडप्रकृतिः चेतनप्रकृतिः रमा विष्णुरपि एकेनैव शब्देन प्रतिपाद्यो भवति। तत्र हि अस्मत् सिद्धान्ते एवं गतिरस्ति, समाकर्षाधिकरणन्यायेन अमुख्यवृत्त्या जीवे जडे शब्दाः प्रवर्तन्ते, मुख्यवृत्त्या रमायां परममुख्यवृत्त्या नारायणे इति वृत्तिसाप्तविध्यम् अस्मत् सिद्धान्ते अङ्गीकृतमस्ति। अक्षरशब्दवाच्यत्वमस्ति, नाम सर्वशब्दवाच्यत्वे किञ्चिदिव सङ्कोचः, केवलं विष्णुपरसूक्तवाच्यत्वं नाङ्गीक्रियते। तथा चतुर्मुखब्रह्मणः मुख्यप्राणस्य गरुडशेष रुद्रादीनां मुख्यप्राणप्रतिपादक रमाप्रतिपादक विष्णुप्रतिपादक अतिरिक्त सूक्तवाच्यत्वम् अङ्गीक्रियते। सीमा विद्यते। एवं सतःपुरुषात् केशलोमानि इति तु अस्मत् सिद्धान्तरीत्या अनायासेन इयं सृष्टिः भवति इत्यस्मिन् अंशे उदाहरणरूपतया प्रदत्तमस्ति। अन्यत् ईशावास्योपनिषदि यदा भवद्भिरुक्तम् आसीत् कुर्वन्नेवेह कर्माणि इत्यत्र अस्माभिस्तु एवं दृष्टमस्ति, द्वैतिनोऽपि अद्वैतिनैव सन्न्यासदशायां शिखायज्ञोपवीतादिकं त्यजन्ति इत्यस्माभिर्दृश्यते। तर्हि भवद्भिस्तावत् साग्रहम् एतत् निरूपितं वर्णाश्रमधर्माणाम् अत्याग एव उपदिष्टः उपनिषदिष्टः इति। तर्हि अस्य समाधानं कथं? तत्र तु स्फुटं भवति, तत्र अनेके ऋषयः भवितुमर्हन्ति। तत्र सम्प्रदायभेदस्य तत्र वाक्यमपि भवत्येव। इदानीमहं वाक्यं न स्फुटं स्मरामि, परन्तु तस्मिन् अवसरे शिखायज्ञोपवेतादिकमपि परमहंसानां त्यागाय भवति इत्येवं विधं वाक्यं प्रायः श्रुतिस्मृतिषु विद्यत एव। अन्यथा अयम् एतावत् कालपर्यन्तम् एष सम्प्रदायः नैव भवेत्। यथा शाखाभेदं कर्मभेदं भिन्नभिन्नशाखिनां यथा भिन्ना एव आचाराः भवन्ति, तथा सन्न्यासेपि चातुर्विध्यमस्ति। कुचीटक हंस परमहंसादिभेदेन तत्रापि विधौ कश्चन भेदः भवितुमर्हति इति प्रतीयते। अपि तु तर्हि गायत्री सन्ध्यादीनाम् अस्तित्वम् इष्यते वा न वा सन्न्यासिनाम्? अस्मत् सम्प्रदाये तु गायत्री विद्यते सन्न्यासिनां, तथा सन्ध्योपासनमप्यस्ति। परन्तु गायत्रीमन्त्रादपि प्रणवमन्त्रः अधिकः सन्न्यासिनां। स एव त्रिसहस्रपर्यन्तं कालत्रये कर्तव्यो भवति। गायत्री तु केवलं 10 संख्याका कर्तव्या इति सम्प्रदाये विद्यते। दशावरार्ध्यं। तत्र केवलम् एतत् अस्माकं सन्देहाय भवति, तस्माद् यज्ञोपवीत्येवाधीत याजयेत् यजेत वा यज्ञस्य प्रसत्यै इति श्रुतिः। अनन्तरं यद्वेदादौ स्वरः प्रोक्तः वेदान्ते च प्रतिष्ठितः इति प्रणवस्य ओमित्येतदक्षमुद्गीतमित्यादिषु वा भवतु, ओमिति ब्रह्मा इति वा भवतु, तस्य वेदस्य सारभूतत्वं च विद्यते, आदावन्ते च गीयमानत्वं च विद्यते। तस्य कृते यज्ञोपवीत अपेक्षा नास्ति इति किञ्चिदिव अस्माकं तत् प्रायः अद्वैतिनाम् अनुकार एव वा इति। न सर्वत्रापि तत्र प्रमाणानि भवन्त्येव। यतोहि तत्र भिन्नभिन्नसम्प्रदायानां वाक्यानि मूलान्येव भवन्ति। वाक्यानाम् अभावे तादृशसम्प्रदायः क्वापि न भवितुमर्हति। एवं तत्र प्रमाणानि तु भवन्ति। केचन सामान्यनियमाः भवन्ति, क्वचित् अपवादोऽपि इष्यते एव सर्वैरपि। अनन्तरं तत्र मुक्तानां स्वरूपविषये यदा भवद्भिरुक्तं
तेषां तु मितं भवति ज्ञानानन्दस्वरूपत्वम् उभयोरप्यस्ति भगवतोऽप्यस्ति मुक्तानामप्यस्ति अपि तु एतत् किञ्चिदिव मम सन्देहं जनयति नामरूप अप्रहाणम् इति भवद्भिरुक्तं नामरूपे विहाय इत्यत्र अविहाय इति विवृतं नामरूपात् विमुक्तः इत्यस्य अमुक्तः इत्येव विवृतम् इति अपि तु मुक्तस्य द्वेधा तत्र सन्देहो जायते नामरूपेण किं कार्यम् इत्येकं नामरूपहेतुः आत्मा चेत् तर्हि तस्य साधनं न सुशकं भवति शरीरगतम् इति तु सर्वैः अभ्युपगतम् अनुभूतं च भवति देवोऽहं मनुष्योऽहम् इत्यादि तावत् ज्ञायते शरीर अनुबन्धेन तावत् कस्यचित् किमपि अहम् एवमस्मि इति अभिमानादिकं भवति अभिमानमूलमेव यदा नश्यति लिङ्गदेहोऽपि नष्टः इति यदा उच्यते सत्यं को हेतुः तदनन्तरमपि नामरूपस्य अस्तित्वे नो चेत् का हानिः सम्यक् सुष्ठु प्रश्नः अयं विद्यते अस्ति तत्र दर्शनभेदः यथा भगवद् रामानुजाचार्यैः श्रीभाष्ये उपवर्णितं तत्र देवत्वादिकम् औपाधिकमेव न नैसर्गिकम् इति माध्वीसिद्धान्तपद्धतिस्तु एवमस्ति जीवेषु ब्रह्मपदयोग्याः जीवाः गरुडपदयोग्याः शेषपदयोग्याः इन्द्रपदयोग्याः इत्येवमादिक्रमेण अनन्ताः जीवगणाः सन्ति परस्परं भिन्ना एव भवन्ति एवम् एवञ्च जीवत्वं न कदापि त्यक्तुं शक्यते एवं जीवत्वं नाम अस्मत्सिद्धान्तरीत्या न लिङ्गशरीरविशिष्टत्वम् अपि तु पराधीनत्वं मितज्ञानादिमत्वमेव जीवत्वम् एवञ्च एतादृशञ्च जीवत्वं यदि स्वाभाविकम् अङ्गीक्रियते मुक्तौ स्वाभाविकमेव शिष्यते नौपाधिकम् तथा च यदि इन्द्रादयो जीवाः भवन्ति ते मुक्तावपि तथैव अवशिष्यन्ते तत्र साधनावसरे शरीरम् आयाति गच्छति च अन्ते तु इन्द्रनामकजीवस्य एतावान् आनन्दः भवति इति तैत्तिरीयश्रुतौ आनन्दतारतम्यं श्रूयते किल तत्र तु अभिप्रायभेदः अस्माकं युष्माकं च अस्ति सः अन्यः परन्तु अस्मत्सिद्धान्तरीत्या आनन्दे तारतम्यम् अङ्गीकृतमस्ति तस्मात् स्वरूपभूतानन्दादिना जीवः मुक्तौ स्वीयमेव आनन्दम् अनुभवति तत्रापि किं भवति नामरूपेण किं नाम इत्येव इन्द्रः इन्द्र शब्देनैव तत्र व्यवह्रियते मुक्तौ तर्हि अनेक इन्द्राः भवितुं शक्नुवन्ति वा अनन्ताः इन्द्राः भवितुम् अर्हन्ति मुक्तौ तत्तत् ब्रह्म पदवीकाले ये च साधनसम्पूर्तिं गताः अनन्ताः इन्द्राः अनन्ताः गरुडशेषादयो भवितुम् अर्हन्ति मुक्तौ अस्मत्सिद्धान्तरीत्या तर्हि केवलं तत्र श्रोत्रियस्य च अकामः तस्य इत्येव वचनमेकं सर्वत्र अनुस्यूतं दृश्यते सत्यं स एको ब्रह्मणानन्दः इत्यस्मादुपर्यपि श्रोत्रस्य च अकामः तस्य तदेव अन्तिमं वाक्यमस्ति तस्मिन् प्रकरणे सैषा आनन्दसमीमांसा इति या प्रारब्धा तस्याः अन्ते तावत् श्रोत्रस्य च अकामः तस्य इत्येव अस्ति सत्यं तर्हि कः सः श्रोत्रियः अकामहतः तस्य तु माध्वी व्याख्या एवमस्ति श्रोत्रियो नाम श्रवणादीनां परिपूर्णं फलं यः प्राप्तवान् सः श्रोत्रियः अकामहतः न केनापि कामेन हतः संसारावस्थायां तु कामहतिः अस्माकम् अनुभवसिद्धा तस्मात् अकामहतत्वश्रोत्रियपदसमानाधिकरण विद्वान् यः प्रतिपादितः मुक्तः इति माध्वी विचारपद्धतिः एवञ्च अकामहतः इत्युक्तौ यत्र संसारावस्थायां सर्वदापि कामहतिः भवति अकामहतत्वं नास्ति एवञ्च अकामहतः श्रोत्रफलं प्राप्तवान् इत्युक्तौ सः मुक्त एव एवञ्च मुक्तानामेव अत्र आनन्दतारतम्यम् उपवर्णितम् इति माध्वी विचारपद्धतिरस्ति तर्हि प्रत्येकं वाक्यं विभिन्नार्थकं वा सर्वत्रापि एकादशवारम् आगच्छति एकादशवारमपि स एव अर्थः भवति सर्वत्रापि प्रकरणे एक एव अर्थः तर्हि सर्वेषां मुक्तानां सर्वाणि आनन्दानि भवन्ति एवं भिन्नान्येव आनन्दानि भवन्ति समुच्चयो वा भेदो वा यतः भेदे एव
स एकः मनुष्यगन्धर्वाणाम् आनन्दः श्रोत्रस्य च अकामहतस्य स एको देवगन्धर्वाणाम् आनन्दः श्रोत्रस्य च अकामहतस्य स एक इन्द्रस्य आनन्दः श्रोत्रस्य च अकामहतस्य भिन्ना भिन्ना एव श्रोत्याः आनन्दाः इति भवद्भिः एवं एवं भिन्ना भिन्ना एव इष्यन्ते। पुण्यम् अस्ति इति भवन्तः मन्यन्ते वा यतः समीचीनं सः एकः व्याख्यानपद्धतिः एवं क्रमेण विद्यते। इदानीं केवलम् अस्माभिः ज्ञायते एव सिद्धान्तविषये ज्ञानमेव अनन्तरम् उपायविषये तत्र भवद्भिः तैत्तिरीय उपनिषदः विवरणावसरे महानारायणोपनिषत् अन्यैः कैश्चित् अन्यत्वेन गण्यते तैत्तिरीयशाखागतम् इति कृत्वा तैत्तिरीय उपनिषन् मध्ये महानारायणस्यापि अन्तर्भावः युज्यते। एवं सत्यं। तत्र तावत् अन्तिमे अनुवाके प्राजापत्योहारिणः सुपर्णेयः प्रजापतिं पितरमुपससार इत्यस्मिन् अनुवाके किं भगवन्तः परमं वदन्ति इति पृच्छ्यते। तर्हि तेन सत्यं तपः दमः शमः दानं धर्मः प्रजननम् इत्याद्युक्तम्। अन्तिमे तावत् न्यास इत्याहुर्मनीषिणो ब्रह्माणम् इत्युक्त्वा तस्मान् न्यासमेषां तपसामतिरिक्तमाहुः इत्युक्तमस्ति। तदुपरि ब्रह्मणे आत्मसमर्पणम् ओमित्यात्मानं युञ्जीत ब्रह्मणे त्वामः सोमित्यात्मानं युञ्जीत इति विवृतमस्ति। अस्माभिस्तु मामेकं शरणं व्रज इति भगवदुक्तेः शरणागतिः प्रपत्तिः अत्र प्रतिपादिता इत्युच्यते। तत्र च एतत् देवानां गुह्यम् इत्युक्तमस्ति। तस्य महिमा च अग्रिमे अनुवाके उच्यते नाम तस्य एवं विदुषः ब्रह्मणो महिमानम् आप्नोति इति फलमपि श्रुतम्। एवं तत्र भवतां विवरणं किमस्ति? अस्माकं सिद्धान्ते तु न्यासः शरणागतिः इत्येवमादिकं सर्वमपि अङ्गीकृतं, परन्तु भक्तेः उपायत्वेन एतत् सर्वम् अङ्गीकृतम् अङ्गत्वेन न तु स्वतन्त्रत्वेन। स्वतन्त्रकारणत्वं तु साक्षात्कारस्य केवलं भक्तेः एव, भक्तेः अङ्गत्वेन शरणागतिः इत्यादिकम् अङ्गीकृतम् अस्ति। एवं सिद्धान्तगतिः। स्वराट् भवति इत्यादि आसीत् भवतु स्वराट् भवति इत्यादीनां कथम् अर्थः विव्रियते? मुक्तस्य विषये स स्वराट् भवति स्वातन्त्र्यं तस्य इष्यते वा? नाम अस्मत् सिद्धान्तरीत्या स्वावरजीवनियन्तृत्वम् उत्तमजीवस्य भवति। तत् शक्यते वा? तत् शक्यते। तर्हि जगद्व्यापारवर्ज्यम् इत्यस्य सत्यं। जगद्व्यापारवर्ज्यं नाम या च सृष्टिः प्रतिकल्पं भवति तत्र वर्ज्यम् इत्येव अर्थः। अस्माकं रीत्या तत्तद्ब्रह्मकल्पे ये जीवाः सृष्ट्यर्थम् आगताः ते सर्वे ब्रह्मणा साकं मुक्ता भवन्ति। एवञ्च तस्मिन् ब्रह्मकल्पे ये अनन्ताः जीवाः भवन्ति ते सर्वे ब्रह्मणा साकं मुक्ता भवन्। तेषां कृते ये तु एकस्य जीवस्य उत्तमा भवन्ति ते सर्वे तत्र नियामकाः भवन्ति। एवं क्रमः। अनन्तरं तत्र जीवानां मध्ये भेदविषये किं प्रमाणं भवद्भिः प्रदर्श्यते? जीवेषु मध्ये स्वरूपतः एव भेदार्थं यो हि कारणं भवति आनन्दतारतम्यार्थमपि किल? एवं। यतः अस्माभिस्तु सर्वत्र जीवानाम् ऐक्यमेव दृश्यते, एकरूपत्वं दृश्यते। यद्यपि नित्यानां चेतनश्चेतनानाम् एको बहूनाम् इति वा द्वासुपर्णासु वा सखाय इति वा यत्र कुत्रापि भेदस्तावत् प्रदर्शितः, तन्मध्ये अन्तः अवान्तरभेदः न दृश्यते इत्यस्माभिः चिन्त्यते। तत्र तु प्रमाणानि निर्दिष्टानि सन्ति। जीवेषु स्वारसिकः कश्चन भेदः विद्यते। मुक्तियोग्याः नाम देव ऋषि पितृप नराः इति मुक्तास्तु पञ्चधा इति प्रमाणम् आचार्यैः उपदिष्टमस्ति। देवाः तत्त्वसङ्ख्याने अस्ति। तत्त्वविवेके विवेकग्रन्थः प्रमाणग्रन्थः भगवता नारायणेन प्रणीतः सृष्ट्यादौ उपदिष्टः। तत्र विद्यमाना एव विषयाः तत्त्वसङ्ख्याने आचार्यपादैः निर्दिष्टाः सन्ति। एवं तत्र स्वाभाविकं वैविध्यम् अस्माभिः अङ्गीकृतमस्ति। तर्हि प्रायः वयं किञ्चिदिव तत्र सन्देहः नास्ति। प्रज्ञाविवेकं लभते भिन्नैः आगमदर्शनैः इति अवश्यम् अस्माभिः एष्टव्यं भवति। अन्यच्च एतत् परस्परं सौकर्यायापि भवति। यदा साक्षात् उपविश्य ज्ञात्वा अनन्तरं तर्हि चिन्ता क्रियते, मननं क्रियते, प्रायः तत् सर्वेषाम् उपकाराय भविष्यति। भवद्भिः एतत् बहु सम्यक् प्रतिपादितमिति कृत्वा वयं भवतां कृते अधमन्नाः स्मः। अनुगृहीतोऽस्मि।
यद्यपि युष्मत्सिद्धान्ते भगवतः उपादानकारणत्वं निमित्तकारणत्वम् उभयमपि अङ्गीकृतमस्ति अभिन्ननिमित्तोपादानकारणत्वं भगवतः उपवर्णितं सत्यं सत्यं तत्र सत्यं सत्यं तत्र ब्रह्मणः उपादानत्वाङ्गीकारे ब्रह्मणः विकाराः सम्पद्यते दोषा भवन्ति इति आक्षेपवारणपुरस्सरं यथा भगवतः निर्दोषत्वं परिरक्षितं भवति तथा पारिभाषिकं किञ्चित् उपादानत्वं तत्र निरूपितमस्ति अवस्थान्तरयोगित्वम् उपादानत्वम् इति न विशिष्टाद्वैतसिद्धान्ते एवं क्रमेण एवञ्च विकारम् अपहायैव तस्य निर्दुष्टत्वादिकं संरक्ष्यैव यथा तत्र उपवर्णनं कृतम् अन्यथा सिद्धान्तस्य अन्तः सत्यं सिद्धान्ते अन्तः गत्वा यदि नावलोक्यते तर्हि इदं विचित्रमिव प्रतीयते उपादानकारणत्वम् अङ्गीक्रियते वा उपादानकारणत्वे भगवतः दोषाः भवन्ति किल कथम् अङ्गीक्रियते इत्युक्तौ तथा न तस्मात् यथा भवद्भिः उक्तदिशा तत्तत् सिद्धान्तग्रन्थाः यदा अस्माभिः ज्ञायन्ते तदा सम्यक् हो येषाम् अभिप्रायः एवम् अस्ति अस्य वाक्यस्य तु इदानीं अस्तीत्येके नायमस्ति इति चैके इति वाक्यस्य त्रेधापि अर्थः भवितुमर्हति कोऽपि निराकर्तुं न सर्वे अर्थाः सर्वत्रापि प्रमाणानि भवन्ति त्रिविधा जिज्ञासा वेदान्ते विहिता एव अस्ति देहातिरिक्तः आत्मा विद्यते न वा इत्यपि जिज्ञासा वेदान्ते विद्यते आत्मनः मुक्तौ ज्ञानमस्ति न वा इत्यपि विप्रतिपत्तिः वेदान्ते चर्चिता विद्यते एवं मुक्तौ नियामकः अस्ति न वा इत्यपि चर्चा विद्यते त्रेधा अर्थः उपवर्णितुं शक्यते सत्यं प्रदर्शितो नियतिः यदृच्छा एवं बहुधा प्रश्नस्तावत् अपेक्षितः एवं ज्ञानस्य स्पष्टता अनुष्ठानपर्यन्तत्वार्थं सत्यं सत्यं सत्यं